नारायण उवाच वाग्देवतायास्तवनं श्रूयतां सर्वकामदं महामुनिर्याज्ञवल्क्यो येन तुष्टावतां पुरा गुरुशापाच्च स मुनिर्हतविद्यो बभूवः तदा जगाम दुःखार्तो रविस्थानं च पुण्यदम् सम्प्राप्य तपसा सूर्यं कोणार्के दृष्टिगोचरे तुष्टाव सूर्यं शोकेन रुरोदच्च पुनः पुनः सूर्यस्तं पाठयामास वेदवेदाङ्गमीश्वरः उवाचस्तु हि वाग्देवीं भक्त्या च स्मृतिहेतवे तमित्युक्त्वा दीननाथो ह्यन्तर्धानं जगामसः मुनिस्नात्वा च तुष्टाव भक्तिनम्रात्मकन्धरः याज्ञवल्क्य उवाच कृपां कुरु जगन्मातर्मामेवं हततेजसं गुरुशापात् स्मृतिभ्रष्टं विद्याहीनं च दुःखितं ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकाम् ग्रन्थनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सत्सभायां च विचारक्षमतां शुभां लुप्तां सर्वां दैववश्यानवं कुरु पुनः पुनः यथाङ्कुरं जनयति भगवन्योगमायया ब्रह्मस्वरूपा परमा ज्योतिरूपा सनातनी सर्वविद्याधिदेवी या तस्यै वाण्यै नमो नमः यया विना जगत्सर्वं शश्वजीवन्मृतं सदा ज्ञानाधिदेवी या तस्यै सरस्वत्यै नमो नमः यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्रिदेवी या तस्यै वाण्यै नमो नमः हिमचन्दनकुन्देन्दुकुमुदाम्भोजसन्निभा वर्णाधिदेवी या तस्यै चाक्षरायै नमो नमः विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सद्भिर्भारत्यै ते नमो नमः यया विनात्र सङ्ख्याकृत् सङ्ख्यां कर्तुं न शक्नुते कालसङ्ख्यास्वरूपाय तस्यै देव्यै नमो नमः व्याख्यास्वरूपाया देवी व्याख्याधिष्ठातृदेवता भ्रमसिद्धान्तरूपाया तस्यै देव्यै नमो नमः स्मृतिशक्तिर्ज्ञानशक्तिर्बुद्धिशक्तिस्वरूपिणी प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः सनत्कुमारो ब्रह्माणं ज्ञानं प्रवच्छयत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा जगाम भगवानात्मा श्रीकृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स च तुष्टावतां ब्रह्मा याज्ञया परमात्मनः चकारत्तत्प्रसादेन तदा सिद्धान्तमुत्तमं यदाप्यनन्तं प्रवच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा त्वां च स तुष्टाव सन्त्रस्तकश्यपाज्ञया ततश्चकार सिद्धान्तं निर्मलं भ्रमभञ्जनं व्यासपुराणसूत्रं च समपृच्छत वाल्मीकिं मौनीभूत सस्मार त्वामेव जगदाम्बिकाम् तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वर सप्राप निर्मलं ज्ञानं प्रमादध्वंसकारणं पुराणं सूत्रं श्रुत्वा स व्यासकृष्णकलोद्भवः त्वां शिशेवे च दध्यौ च शतवर्षं च पुष्करे
तदा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तदा वेदविभागं च पुराणानि चकारः यदा महेन्द्रे प्रपच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चिन्त्य तस्यै ज्ञानं दधौ विभुः प्रपच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च स त्वां दध्वौ च पुष्करे तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम् अध्यापिताश्च यै शिष्या यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चिन्त्य प्रवर्तन्ते सुरेश्वरी त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैतीन्द्रैश्च सुरैश्चापि ब्रह्मविष्णुशिवादिभिः जडीभूतसहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तौमि तामेकास्येन मानवः इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदच्च मुहुर्मुहुः तदा ज्योतिस्वरूपा सा तेना दृष्ट्याप्युवाच तं सुकवीन्द्रो भवेत्युक्त्वा वैकुण्ठं च जगामः याज्ञवल्क्यकृतं वाणीस्तोत्रं यः सम्यक् पठे स कवीन्द्रो महावाग्मी बृहस्पतिसमो भवेत् महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठे स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम् नारायण उवाच वाग्देवतायास्तवनं श्रूयतां सर्वकामदं महामुनिर्याज्ञवल्क्यो येन तुष्टावतां पुरा गुरुशापाच्च स मुनिर्हतविद्यो बभूवः तदा जगाम दुःखार्तो रविस्थानं च पुण्यदम् सम्प्राप्य तपसा सूर्यं कोणार्के दृष्टिगोचरे तुष्टाव सूर्यं शोकेन रुरोदच्च पुनः पुनः सूर्यस्तं पाठयामास वेदवेदाङ्गमीश्वरः उवाच स्तुहि वाग्देवीं भक्त्या च स्मृतिहेतवे तमित्युक्त्वा दीननाथो ह्यन्तर्धानं जगामसः मुनिस्नात्वा च तुष्टाव भक्तिनम्रात्मकन्धरः याज्ञवल्क्य उवाच कृपां कुरु जगन्मातर्मामेवं हततेजसं गुरुशापात् स्मृतिभ्रष्टं विद्याहीनं च दुःखितं ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकाम् ग्रन्थनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सत्सभायां च विचारक्षमतां शुभां लुप्तां सर्वां दैववश्यानवं कुरु पुनः पुनः यथाङ्कुरं जनयति भगवन्योगमायया ब्रह्मस्वरूपा परमा ज्योतिरूपा सनातनी सर्वविद्याधिदेवी या तस्यै वाण्यै नमो नमः यया विना जगत्सर्वं शश्वजीवन्मृतं सदा ज्ञानाधिदेवी या तस्यै सरस्वत्यै नमो नमः यया विना जगत्सर्वं मूकमुन्मत्तवत् सदा वागधिष्ठात्रिदेवी या तस्यै वाण्यै नमो नमः हिमचन्दनकुन्देन्दुकुमुदाम्भोजसन्निभा वर्णाधिदेवी या तस्यै चाक्षरायै नमो नमः विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सद्भिर्भारत्यै ते नमो नमः
यया विनात्र सङ्ख्याकृत् सङ्ख्यां कर्तुं न शक्नुते कालसङ्ख्यास्वरूपाय तस्यै देव्यै नमो नमः। व्याख्यास्वरूपाया देवी व्याख्याधिष्ठातृदेवता भ्रमसिद्धान्तरूपाया तस्यै देव्यै नमो नमः। स्मृतिशक्तिर्ज्ञानशक्तिर्बुद्धिशक्तिस्वरूपिणी प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः। सनत्कुमारो ब्रह्माणं ज्ञानं प्रवच्छयत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा जगाम भगवानात्मा श्रीकृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा। स च तुष्टावतां ब्रह्मा याज्ञया परमात्मनः चकारत्तत्प्रसादेन तदा सिद्धान्तमुत्तमं। यदाप्यनन्तं प्रवच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः। तदा त्वां च स तुष्टाव सन्त्रस्तकश्यपाज्ञया ततश्चकार सिद्धान्तं निर्मलं भ्रमभञ्जनं। व्यासपुराणसूत्रं च समपृच्छत वाल्मीकिं मौनीभूत सस्मार त्वामेव जगदाम्बिकाम्। तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वर स प्राप निर्मलं ज्ञानं प्रमादध्वंसकारणं। पुराणं सूत्रं श्रुत्वा स व्यासकृष्णकलोद्भवः त्वां शिशेवे च दध्यौ च शतवर्षं च पुष्करे। तदा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तदा वेदविभागं च पुराणानि चकारः। यदा महेन्द्रे प्रपच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चिन्त्य तस्यै ज्ञानं दधौ विभुः। प्रपच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च स त्वां दध्वौ च पुष्करे। तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम्। अध्यापिताश्च यै शिष्या यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चिन्त्य प्रवर्तन्ते सुरेश्वरी। त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैतीन्द्रैश्च सुरैश्चापि ब्रह्मविष्णुशिवादिभिः। जडीभूतसहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तौमि तामेकास्येन मानवः। इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदच्च मुहुर्मुहुः। तदा ज्योतिस्वरूपा सा तेना दृष्ट्याप्युवाच तं सुकवीन्द्रो भवेत्युक्त्वा वैकुण्ठं च जगामः। याज्ञवल्क्यकृतं वाणीस्तोत्रं यः सम्यक् पठे स कवीन्द्रो महावाग्मी बृहस्पतिसमो भवेत्। महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठेत् स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम्। नारायण उवाच वाग्देवतायास्तवनं श्रूयतां सर्वकामदं महामुनिर्याज्ञवल्क्यो येन तुष्टावतां पुरा। गुरुशापाच्च स मुनिर्हतविद्यो बभूवः तदा जगाम दुःखार्तो रविस्थानं च पुण्यदम्। सम्प्राप्य तपसा सूर्यं कोणार्के दृष्टिगोचरे
तुष्टाव सूर्यं शोकेन रुरोदच्च पुनः पुनः सूर्यस्तं पाठयामास वेदवेदाङ्गमीश्वरः उवाचस्तु हि वाग्देवीं भक्त्या च स्मृतिहेतवे तमित्युक्त्वा दीननाथो ह्यन्तर्धानं जगामसः मुनिस्नात्वा च तुष्टाव भक्तिनम्रात्मकन्धरः याज्ञवल्क्य उवाच कृपां कुरु जगन्मातर्मामेवं हततेजसं गुरुशापात् स्मृतिभ्रष्टं विद्याहीनं च दुःखितं ज्ञानं देहि स्मृतिं देहि विद्यां विद्याधिदेवते प्रतिष्ठां कवितां देहि शक्तिं शिष्यप्रबोधिकाम् ग्रन्थनिर्मितशक्तिं च सच्छिष्यं सुप्रतिष्ठितं प्रतिभां सत्सभायां च विचारक्षमतां शुभां लुप्तां सर्वां दैववश्यानवं कुरु पुनः पुनः यथाङ्कुरं जनयति भगवन्योगमायया ब्रह्मस्वरूपा परमा ज्योतिरूपा सनातनी सर्वविद्याधिदेवी या तस्यै वाण्यै नमो नमः यया विना जगत्सर्वं शश्वजीवन्मृतं सदा ज्ञानाधिदेवी या तस्यै सरस्वत्यै नमो नमः यया विना जगत्सर्वं मूकमुन्मत्तवत्सदा वागधिष्ठात्रिदेवी या तस्यै वाण्यै नमो नमः हिमचन्दनकुन्देन्दुकुमुदाम्भोजसन्निभा वर्णाधिदेवी या तस्यै चाक्षरायै नमो नमः विसर्गबिन्दुमात्राणां यदधिष्ठानमेव च इत्थं त्वं गीयसे सद्भिर्भारत्यै ते नमो नमः यया विनात्र सङ्ख्याकृत् सङ्ख्यां कर्तुं न शक्नुते कालसङ्ख्यास्वरूपाय तस्यै देव्यै नमो नमः व्याख्यास्वरूपाया देवी व्याख्याधिष्ठातृदेवता भ्रमसिद्धान्तरूपाया तस्यै देव्यै नमो नमः स्मृतिशक्तिर्ज्ञानशक्तिर्बुद्धिशक्तिस्वरूपिणी प्रतिभाकल्पनाशक्तिर्या च तस्यै नमो नमः सनत्कुमारो ब्रह्माणं ज्ञानं प्रवच्छयत्र वै बभूव जडवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा जगाम भगवानात्मा श्रीकृष्ण ईश्वरः उवाच सत्तमं स्तोत्रं वाण्या इति विधिं तदा स च तुष्टावतां ब्रह्मा याज्ञया परमात्मनः चकारत्तत्प्रसादेन तदा सिद्धान्तमुत्तमं यदाप्यनन्तं प्रवच्छ ज्ञानमेकं वसुन्धरा बभूव मूकवत्सोऽपि सिद्धान्तं कर्तुमक्षमः तदा त्वां च स तुष्टाव सन्त्रस्तकश्यपाज्ञया ततश्चकार सिद्धान्तं निर्मलं भ्रमभञ्जनं व्यासपुराणसूत्रं च समपृच्छत वाल्मीकिं मौनीभूत सस्मार त्वामेव जगदाम्बिकाम् तदा चकार सिद्धान्तं त्वद्वरेण मुनीश्वर सप्राप निर्मलं ज्ञानं प्रमादध्वंसकारणं पुराणं सूत्रं श्रुत्वा स व्यासकृष्णकलोद्भवः त्वां शिशेवे च दध्यौ च शतवर्षं च पुष्करे तदा त्वत्तो वरं प्राप्य स कवीन्द्रो बभूवः तदा वेदविभागं च पुराणानि चकारः यदा महेन्द्रे प्रपच्छ तत्त्वज्ञानं शिवाशिवं क्षणं त्वामेव सञ्चिन्त्य तस्यै ज्ञानं दधौ विभुः प्रपच्छ शब्दशास्त्रं च महेन्द्रश्च बृहस्पतिं दिव्यं वर्षसहस्रं च स त्वां दध्वौ च पुष्करे
तदा तत्त्वो वरं प्राप्य दिव्यं वर्षसहस्रकम् उवाच शब्दशास्त्रं च तदर्थं च सुरेश्वरम् अध्यापिताश्च यै शिष्या यैरधीतं मुनीश्वरैः ते च त्वां परिसञ्चिन्त्य प्रवर्तन्ते सुरेश्वरी त्वं संस्तुता पूजिता च मुनीन्द्रमनुमानवैः दैतीन्द्रैश्च सुरैश्चापि ब्रह्मविष्णुशिवादिभिः जडीभूतसहस्रास्य पञ्चवक्त्रश्चतुर्मुखः यां स्तोतुं किमहं स्तौमि तामेकास्येन मानवः इत्युक्त्वा याज्ञवल्क्यश्च भक्तिनम्रात्मकन्धरः प्रणनाम निराहारो रुरोदच्च मुहुर्मुहुः तदा ज्योतिस्वरूपा सा तेना दृष्ट्याप्युवाच तं सुकवीन्द्रो भवेत्युक्त्वा वैकुण्ठं च जगामः याज्ञवल्क्यकृतं वाणीस्तोत्रं यः सम्यक् पठे स कवीन्द्रो महावाग्मी बृहस्पतिसमो भवेत् महामूर्खश्च दुर्मेधा वर्षमेकं च यः पठेत् स पण्डितश्च मेधावी सुकविश्च भवेत् ध्रुवम् इति श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारदनारायणसंवादे याज्ञवल्क्योक्तवाणीस्तवनं नाम पञ्चमोऽध्यायः।